Rigveda Samhita, the structure of Rita. The hymns return to the technical architecture of the sacred order, affirming the sequence and components of the sacrifice. The order is presented as an affirmation of what exists, where the sun and rivers follow their established forms. Brihaspati is called upon to ensure that correct utterance aligns the ritual with the cosmic pattern. Soma is praised as a transformative process where the plant becomes a sacred presence through filtration and mixing. The Marutas accompany Indra as a collective force, moving in unison to sustain the order. These hymns perpetuate the unchanging structure of the ritual and the universe. ಋಗ್ವೇದ ಸಂಹಿತ ಸ್ನೇಹದ ಬೆಳೆ. ಈಗ ದೃಷ್ಟಿಯು ಸಂಬಂಧದೆಡೆಗೆ ತಿರುಗುತ್ತದೆ. ಇದು ಕೇವಲ ದೂರದಿಂದ ಮಾಡುವ ಭಕ್ತಿಯಲ್ಲ, ಬದಲಿಗೆ ನಿಕಟ ಮತ್ತು ನಿಜವಾದ ಸ್ನೇಹದ ಭಾವ. ದೇವತೆಗಳು ಮತ್ತು ಸಾಧಕರು ಒಡೆಯ ಮತ್ತು ಸೇವಕನಾಗಿಯಲ್ಲ, ಬದಲಿಗೆ ಸಂಗಾತಿಗಳಾಗಿ, ಮಿತ್ರರಾಗಿ ಮತ್ತು ಅದೇ ಜ್ಞಾನದ ಬೆಳೆಯನ್ನು ಹಂಚಿಕೊಳ್ಳುವ ಸ್ನೇಹಿತರಾಗಿ ಭೇಟಿಯಾಗುವ ಸ್ತೋತ್ರಗಳನ್ನು ನಾವು ಈಗ ಪ್ರವೇಶಿಸುತ್ತಿದ್ದೇವೆ. ಇಲ್ಲಿ ದೇವತೆಗಳನ್ನು ಅಂತರಂಗದ ಪ್ರೀತಿಯಿಂದ ಆವಾಹಿಸಲಾಗುತ್ತದೆ. ಇಂದ್ರದೇವನವರನ್ನು ಸಖಾ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ, ಅಂದರೆ ಸ್ನೇಹಿತ, ಸಹಚರ ಮತ್ತು ಶಕ್ತಿಯನ್ನು ಹಂಚಿಕೊಳ್ಳುವವರು ಇವರು. ಅಗ್ನಿದೇವನವರು ಅತಿಥಿಯಾಗಿ ಬಂದು ಕುಟುಂಬದ ಸದಸ್ಯರಾಗುವವರು. ಅಶ್ವಿನಿ ದೇವತೆಗಳು ನಿಮ್ಮ ಪಕ್ಕದಲ್ಲಿಯೇ ಕುಳಿತು ಚಿಕಿತ್ಸೆ ನೀಡುವ ವೈದ್ಯರಾಗಿದ್ದಾರೆ. ಇಲ್ಲಿ ಸ್ವರ್ಗ ಮತ್ತು ಭೂಮಿಯ ನಡುವಿನ ಅಂತರ ಕಡಿಮೆಯಾಗುತ್ತದೆ. ದಿವ್ಯತೆಯು ಇನ್ನು ಮುಂದೆ ಕೇವಲ ಮೇಲೆ ಅಲ್ಲ, ಅದು ನಿಮ್ಮ ಪಕ್ಕದಲ್ಲಿಯೇ ಇದೆ. ಈ ಸ್ತೋತ್ರಗಳು ಪರಸ್ಪರ ನೈವೇದ್ಯದ ಬಗ್ಗೆ ಮಾತನಾಡುತ್ತವೆ. ಭಕ್ತರು ಸ್ತುತಿ, ಕೃತಜ್ಞತೆ ಮತ್ತು ಹೊಲದ ಹಣ್ಣುಗಳನ್ನು ನೀಡುತ್ತಾರೆ. ದೇವತೆಗಳು ರಕ್ಷಣೆ, ಒಳನೋಟ ಮತ್ತು ಋತುವಿನ ಮಳೆಯನ್ನು ನೀಡುತ್ತಾರೆ. ಇದು ಕೇವಲ ವ್ಯವಹಾರವಲ್ಲ, ಇದೊಂದು ಪವಿತ್ರ ಸ್ನೇಹ. ಇದು ವಿಶ್ವಾಸದಿಂದ ನೇಯ್ದ ಬಂಧ ಮತ್ತು ಹಂಚಿಕೊಂಡ ಸಾನ್ನಿಧ್ಯದ ಸಂತೋಷದಲ್ಲಿ ಆಚರಿಸುವ ಹಬ್ಬವಾಗಿದೆ. ಆಧ್ಯಾತ್ಮಿಕ ಮಟ್ಟದಲ್ಲಿ ಈ ಮಂಡಲವು ಭಕ್ತಿಯು ಸಹವಾಸದೊಳಗೆ ಪಕ್ವವಾಗುವುದನ್ನು ಸೂಚಿಸುತ್ತದೆ. ಸಾಧಕರು ಇನ್ನು ಮುಂದೆ ಕೇವಲ ಅಗತ್ಯಕ್ಕಾಗಿ ಪ್ರಾರ್ಥನೆ ಮಾಡುವುದಿಲ್ಲ, ಬದಲಿಗೆ ಸಂಬಂಧದ ಪ್ರೀತಿಗಾಗಿ ಪ್ರಾರ್ಥಿಸುತ್ತಾರೆ. ಹೃದಯವು ದಿವ್ಯತೆಯೊಂದಿಗೆ ಸಂವಾದ ಮಾಡಲು ಎಷ್ಟು ಮಾತನಾಡುತ್ತದೆಯೋ ಅಷ್ಟು ಆಲಿಸಲು ಮತ್ತು ಉದಾರವಾಗಿ ಸ್ವೀಕರಿಸಲು ಇಲ್ಲಿ ಕಲಿಯುತ್ತದೆ. ಇಲ್ಲಿ ಪವಿತ್ರವಾದದ್ದನ್ನು ಕಂಡು ಭಯಪಡುವುದಿಲ್ಲ, ಅದರೊಂದಿಗೆ ಸ್ನೇಹ ಬೆಳೆಸಲಾಗುತ್ತದೆ. ಹೀಗೆ ಈ ಮಾರ್ಗವು ಪವಿತ್ರ ಅಂತರಂಗದಾಗುತ್ತದೆ. ನೀವು ಅತ್ಯಂತ ವಿಶ್ವಾಸಾರ್ಹ ಸ್ನೇಹಿತನೊಂದಿಗೆ ನಡೆಯುವಂತೆ ದೇವತೆಗಳೊಂದಿಗೆ ನಡೆಯಲು ಇಲ್ಲಿ ಆಹ್ವಾನಿತರಾಗಿದ್ದೀರಿ. ಸಂದೇಹದ ಹೊಲಗಳ ಮೂಲಕ ಮತ್ತು ಬದಲಾವಣೆಯ ನದಿಗಳಾದ್ಯಂತ ಸತ್ಯದ ಅದೇ ಆಕಾಶದ ಕೆಳಗೆ ನಡೆಯುವ ಪಯಣವಿದು. ಈ ಬೆಳೆಯು ಕೇವಲ ಧಾನ್ಯದ್ದಲ್ಲ, ಅದು ವಿಶ್ವಾಸದ್ದು. ಇದು ಕೇವಲ ಒಳನೋಟದ್ದಲ್ಲ, ಅದು ಬಂಧುತ್ವದ್ದೂ ಹೌದು. ನಿಮ್ಮ ಭಕ್ತಿಯು ಸ್ನೇಹದಲ್ಲಿ ಪಕ್ವವಾಗಲಿ, ನಿಮ್ಮ ಪ್ರಾರ್ಥನೆಗಳು ಸಂಭಾಷಣೆಗಳಾಗಲಿ, ಮತ್ತು ಈ ಯಾತ್ರೆಯಲ್ಲಿ ನೀವು ಎಂದಿಗೂ ಏಕಾಂಗಿಯಲ್ಲ ಎಂದು ನಿಮ್ಮ ಆತ್ಮದ ಆಳದಲ್ಲಿ ತಿಳಿಯಿರಿ, ಏಕೆಂದರೆ ದಿವ್ಯತೆಯು ಒಬ್ಬ ಸ್ನೇಹಿತನು ಮತ್ತೊಬ್ಬ ಸ್ನೇಹಿತನೊಂದಿಗೆ ನಡೆಯುವಂತೆ ನಿಮ್ಮೊಂದಿಗೆ ಸದಾ ನಡೆಯುತ್ತದೆ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ವಜಂಘತ್ವಾ ಸುತಾವಂತಾಪೋರಕ್ತಬಲಿಹಿಷಃ ಪವಿತ್ರಸ್ಯ ಪ್ರಸ್ರವಣೇಷು ವೃತ್ರಹಂ ಬಲಿಸ್ತೋತಾರ ಆಸತೆ ಸ್ವರಂ ಜಿತ್ವಾ ಸುತೇನ ರೋಪಸೋ ವಿರೇಕಮುಖಿನಾಃ ಕದಾಸುತಂ ತ್ರಿಷಾಣವೋಗಾಗಮಹಿಂದ್ರಸ್ವಬ್ಧೀವವಂಸಗಃ ಕಣ್ವೇಭಿರ್ದೃಷ್ಟವಾಧೃಷದ್ವಾಜಂ ದರ್ಶಿ ಸಹಸ್ರಿಣಂ ವಿಸಂಗರೂಪಂ ಅಘವನ್ವಿತರ್ಷಣೆ ಭಕ್ಷುಗೋಮಂತಮೀಮಹೇ ಆಹಿಗಾಯಾಂಧ ಸೋಮದ ಇಂದ್ರಾಯ ಮೇಧ್ಯಾತಿಥೇ ಯಸ್ಸಂವಿಶ್ವೋ ಹರ್ಯೋ ಯಸ್ಸುತೆ ಸದಾ ವಜ್ರೀರಥೋ ಹಿರಣ್ಯಯಾಃ ಯಸ್ಸೂಷವ್ಯಸ್ಸು ದಕ್ಷಿಣಯೋ ಯಸ್ಸುಕ್ರದುರ್ಘೃಣೇ ಯಹಾಕರಃ ಸಹಸ್ರಾಗಃ ಸ್ವತಾಮಘ ಇಂದ್ರೋ ಯಃ ಪೂರ್ಭಿಲಾರಿತಃ
यो धृषितो यो वृतो यो अस्ति श्मश्रूषु श्रितः विभूतव्यम् नश्च वनः पुरुष्टुतः कृत्वा गौरीवसाकिनः कयीम् वेदसुते स चापि बन्तम् कद्वयो दधे अयम् यः पुरो विभिरत्योजसामम् दानः शिप्यन्धसः दानामृगो न वारणः पूरुत्रा चरथम् दधे निष्वानियमता सुते गमो महांश्च रस्योजसा यमुग्रः संनिष्ठृतस्थिरो रणाय संस्कृतः यदि स्तोतुर्मघवा शृणबद्धवम्नेन्द्रो योषत्यागमत् सत्यमित्था वृषेदसि वृषजूतिर्नो वृतः वृषाह्युग्रशृङ्गिषे परावति वृषो अर्वावति श्रुतः वृषणस्ते अभीसवो वृषाकसा हिरण्यजी वृषारथो मघभन् वृषणा हरी वृषात्वम् सदक्रतो वृषासोता सुनोतु ते वृषम् ऋजि गृह्णाभरा वृषाः दधन्ते वृषणम् नजीष्वातुभ्यम् सादर्हरीणाम् येन्द्रयायीतये मधुरविष्ठसोम्यम् नायमच्छा मघवा शृणभद्गिरो ब्रह्मोक्तज सुक्रतुः अहम् कृत्वा रथेष्ठामाघरजो रथयुजः तिरश्चीदर्यम् समनानि वृत्रहन्नन्येषाम् व्यासदक्रतो अस्माकमद्याम् दमम् स्तोमम् धिष्वमहामः अस्माकम् ते सवनासम् तु सन्तमामदायद्युक्षसोमपाः न हिषस्तवनो मम शास्त्रे अन्यश्चरण्यति यो अस्मान्नीलरानयत् इन्द्रश्चिद्घातुरब्रवीस्त्रियः हास्यम् मनः उतो अहकृतम् रघुम् सप्तीजिद्घामदच्युता मिथुनावहतो रथम् ये वेद्धोर्विष्णमुत्तरा अधः पश्य स्वमोपरि सन्तराम् पादकौहरा माते कशप्लकौदृशम् श्रीः ब्रह्मा बभूवीथ येन्द्रजाहि हरिभिरुपकन्वस्य सुष्ठुतिम् दिवो अमुष्यसासतो दिवम् यजदीवावसो आत्वाग्राभावदनम् नियसोमी घोषेण यच्छतु दिवो अमुष्यसासतो दिवम् जयदीवावसो अत्राविनेमिरेषामुराम् न धूनुते वृकाः दिवो अमुष्यसासतो दिवम् जयदीवावसो आत्वा जिहावसेहवम् देवाजसातये दिवो अमुष्यसासतो दिवम् जयदीवावसो दधाविते सुतानाम् कृष्णेन पूर्वपाय्यम् दिवो अमुष्यसासतो दिवम् जयदीवावसो स्मत्पूरम् धर्मागहि विश्वतो धीर्मभूतये दिवो अमुष्यसासतो दिवम् जयदीवावसो आनो याहि महेमते सहस्रोते सतामघ दिवो अमुष्यसासतो दिवम् जयदीवावसो आत्वा होता मनुर्हितो देवत्रावक्षरीढ्याः दिवो अमुष्यसासतो दिवम् जयदीवावसो आत्मा मदच्युता हरीशेनम् पक्षेव वक्षतः दिवो अमुष्यसासतो दिवम् जयदीवावसो आजाह्यर्यापरिस्वाहा सोमस्य पीतये दिवो अमुष्यसासतो दिवम् जयदीवावसो आनो जाह्युपसृत्युक्थेषूरणया इह दिवो अमुष्यसासतो दिवम् जयदीवावसो
स्वरूपैरासुनो गहि संहृतैः संहृता स्वः दिवो अमुष्यता सतो दिवम् जयति वावसो आयाहि पर्वतेभ्यः समुद्रस्याधिविष्टपाः दिवो अमुष्यसा सतो दिवम् जयति वावसो आमोगव्यान्यस्या सहस्रासूरदद्रिः दिवो अमुष्यसा सतो दिवम् जयति वावसो आनः सहस्रशोभरायुतानि शतानि च दिवो अमुष्यसा सतो दिवम् जयति वावसो आयदिन्द्रश्च तद्वाहे सहस्रम् वसूरोजिषः ओजिष्ठमस्युम् पशुम् यरिद्रावातरम् वसो रुषासो रघुष्यताः ध्यायम् ते सूर्यायिव आरावतस्य रातिषु द्रवश्चक्रेष्वासिषु तिष्ठाम्बरस्य मध्या अग्निनेन्द्रेण वरुणेन विष्णूनादित्यैरुद्रैर्वसुभिः स चाभुवाः सजोषसा मुषसा सूर्येण च सोमम् पिबतमस्विना विश्वाभिर्देभिर्भुवनेन वाजिना दिवा पृथिव्याद्रिभिः स चाभुवाः सजोषसा मुषसा सूर्येण च सोमम् पिबतमस्विना विश्वैस्त्रिभिरेकादशैर्याद्भिर्मरुद्भिर्भृगुभिः स चाभुवाः सजोषसा मुषसा सूर्येण च सोमम् पिबतमस्विना जुषेधाम् यज्ञम् बोधतम् नवस्य मे विश्वेहजे भौसवनावगच्छतम् सजोषसा मुषसा सूर्येण चेषम् नो वोढमस्विना सोमम् जुषेधाञ्जुपसेव कन्यनाम् विश्वेहजे भौसवनावगच्छतम् सजोषसा मुषसा सूर्येण चेषम् नो वोढमस्विना गिरो जुषेधामध्वरम् जुषेधाम् विश्वेहजे भौसवनावगच्छतम् सजोषसा मुषसा सूर्येण चेषम् नो वोढमस्विना हारिद्रमेव पतथो वने दुःखसोमम् सुतम् महिषेवावगच्छतः सजोषसा मुषसा सूर्येण चक्रिर्भक्तिर्जातमस्विना हंसावीव पतथो अध्वगावीव सोमम् सुतम् महिषेवावगच्छतः सजोषसा मुषसा सूर्येण चक्रिर्भक्तिर्जातमस्विना श्येनावीव पतथो हव्यदातये सोमम् सुतम् महिषेवावगच्छतः सजोषसा मुषसा सूर्येण चक्रिर्भक्तिर्जातमस्विना विवादम् च तृप्नुतम् चाजगच्छतम् प्रजाम् च धत्तम् द्रवीणम् च धत्तम् सजोषसा मुषसा सूर्येण चोर्जम् नो धत्तमस्विना जयतम् च प्रस्तूतम् च प्रजावतम् प्रजाम् च धत्तम् द्रवीणम् च धत्तम् सजोषसा मुषसा सूर्येण चोर्जम् नो धत्तमस्विना हतम् च शत्रून्यतम् च मित्रिणः प्रजाम् च धत्तम् द्रवीणम् च धत्तम् सजोषसा मुषसा सूर्येण चोर्जम् नो धत्तमस्विना मित्रावरुणवन्ता उत धर्मवन्ता मरुत्वम् ताजरितुर्गच्छतो हवम् सजोषसा मुषसा सूर्येण चादिनित्यैर्यातमस्विना अङ्गीरस्वन्ता उत विष्णुवन्ता मरुत्वम् ताजरितुर्गच्छतो हवम् सजोषसा मुषसा सूर्येण चादिनित्यैर्यातमस्विना ऋभुवन्ता ऋषणाभाजवन्ता मरुत्वम् ताजरितुर्गच्छतो हवम्
सजोषसा उषसा सूर्येण चादित्यैर्यातमश्रिया ब्रह्मा जिन्वतमुत जिन्वतम् धियो हतम् रक्षाम् दिशेधतममीवाः सजोषसा उषसा सूर्येण च सोमम् सुन्वतो अश्विना क्षत्रम् जिन्वतमुत जिन्वतम् हतम् रक्षाम् दिशेधतममीवाः सजोषसा उषसा सूर्येण च सोमम् सुन्वतो अश्विना धेनोर्जिन्वतमुत जिन्वतम् विशो हतम् रक्षाम् दिशेधतममीवाः सजोषसा उषसा सूर्येण च सोमम् सुन्वतो अश्विना अत्रेरिवसृणतम् सूर्यस्तूतिम् श्यावास्वस्य सुन्वतो मदच्युता सजोषसा उषसा सूर्येण राश्रीनातिरो अह्नम् सर्गाङ्गिवसृजतम् सृष्टुभिरुपस्यावास्वस्य सुन्वतो मदच्युता सजोषसा उषसा सूर्येण राश्रीनातिरो अह्नम् रश्मीङ्ग्रीवयच्छतमध्वरामुपस्यावास्वस्य सुन्वतो मदच्युता सजोषसा उषसा सूर्येण चाश्विनातिरो अह्नम् अर्वाग्रथम् नियच्छतम् पिबतम् सौम्यम् मधु आयातमस्यागतमवस्युर्वामहम् भूपे धत्तम् रत्नानि दासुषे नमो भागे प्रस्थीते अध्वरेण राविवक्षणस्य पीतये आयातमस्विनागतमवस्युर्वामहम् भूपे धत्तम् रत्नानि दासुषे स्वाहा कृतस्य ब्रह्मवतम् सुतस्य देवाबन्धसः आयातमस्विनागतमवस्युर्वामहम् भूपे धत्तम् रत्नानि दासुषे अमितासीसुन्वतो वृक्षबर्हिषः पिबासो मम्मदाजकम् सदक्रतो यन्ते भागमधारयन् विश्वास्येहानः प्लुतानाहुरुद्रजः समप्सु जिन्मरुत्वाङ्गिन्द्रसत्त्वते रावस्तोतारम् मघवन्नभत्वाम् पिबासो मम्मदाजकम् सदक्रतो यन्ते भागमधारयन् विश्वास्येहानः प्लुतानाहुरुद्रजः समप्सु जिन्मरुत्वाङ्गिन्द्रसत्त्वते ऊर्ध्वदेवाङ्गवस्योजसा त्वाम् पिबासो मम्मदाजकम् सदक्रतो यन्ते भागमधारयन् विश्वास्येहानः प्लुतानाहुरुद्रजः समप्सु जिन्मरुत्वाङ्गिन्द्रसत्त्वते जनिता दिवो जनिता पृथिव्याः पिबासो मम्मदाजकम् सदक्रतो यन्ते भागमधारयन् विश्वास्येहानः प्लुतानाहुरुद्रजः समप्सु जिन्मरुत्वाङ्गिन्द्रसत्त्वते जनिता स्वानाम् जनिता गवामसि पिबासो मम्मदाजकम् सदक्रतो यन्ते भागमधारयन् विश्वास्येहानः प्लुतानाहुरुद्रजः समप्सु जिन्मरुत्वाङ्गिन्द्रसत्त्वते अत्रीणाम् सोममद्रिवो महस्कृधिपिबासो मम्मदाजकम् सदक्रतो यन्ते भागमधारयन् विश्वास्येहानः प्लुतानाहुरुद्रजः समप्सु जिन्मरुत्वाङ्गिन्द्रसत्त्वते श्यावास्वस्य सुन्वतस्तथा शृणु यथा शृणो रथे कर्माणि गृह्णवतः प्रत्रतस्युमाविदत्वमेकयन् ऋषाद्यैन्द्रब्रह्माणि वर्धयन्
प्रेयम् ब्रह्मवृत्रसूर्येष्वाभिधः प्रसुम्बरः स जीवत इन्द्रविश्वाभिरूतिभिः माध्यम् दिनस्य सवनस्य वृत्रहन्नवेद्यपि भासोमस्य वज्रिवः सेहान उग्रकृतानाभिदृघः स जीवत इन्द्रविश्वाभिरूतिभिः माध्यम् दिनस्य सवनस्य वृत्रहन्नवेद्यपि भासोमस्य वज्रिवः एकरालस्य भुवनस्य राजसि स जीवत इन्द्रविश्वाभिरूतिभिः माध्यम् दिनस्य सवनस्य वृत्रहन्नवेद्यपि भासोमस्य वज्रिवः सस्थावानाय वयसि त्वमेक इच्छा जीवत इन्द्रविश्वाभिरूतिभिः माध्यम् दिनस्य सवनस्य वृत्रहन्नवेद्यपि भासोमस्य वज्रिवः क्षेमस्य च प्रयुजश्च त्वमीशिषे स जीवत इन्द्रविश्वाभिरूतिभिः माध्यम् दिनस्य सवनस्य वृत्रहन्नवेद्यपि भासोमस्य वज्रिवः क्षत्राय त्वमवसिलत्वमाविध स जीवत इन्द्रविश्वाभिरूतिभिः माध्यम् दिनस्य सवनस्य वृत्रहन्नवेद्यपि भासोमस्य वज्रिवः श्यावास्वस्य रेभतस्तथा शृणु यथा शृणोरग्रेः कर्माणि कृण्वतः प्रत्रसदस्युमाविध त्वमेकयन् ह्यनिन्द्रक्षत्राणि वर्धयन् यज्ञस्य हि स्थरित्विजासस्मीवाजेषु कर्मसु इन्द्राग्नेतस्य बोधतम् दोषासारथयावानावृत्रहणापराजिता इन्द्राग्नेतस्य बोधतम् इदम् वाम् मधिरम् मध्वदुक्षम् नद्रीभिर्नराः इन्द्राग्नेतस्य बोधतम् जुषेधाम् यज्ञमिष्टये सुतम् सोमम् सधस्तुति इन्द्राग्नि आगतम् नरा इमाजुषेधाम् राजायभिर्हव्यान्योहसोः इन्द्राग्नि आगतम् नरा इमाम् राजत्रवर्तनिम् जुषेधाम् सुष्टुतिम् मम इन्द्राग्नि आगतम् नरा प्रातर्यावाभिरागतम् देवेभिर्जेन्यावसु इन्द्राग्नि सोमपीतये श्यावास्वस्य सम्पतोक्रीणाम् शृणुतम् भवम् इन्द्राग्नि सोमपीतये एवावामह्वभूतये यथाहुमन्तमे धीराः इन्द्राग्नि सोमपीतये आहम् सरस्वतीवतोरिन्द्राज्ञोरो वृणे याभ्याम् गायत्र मृत्यसे अग्निमस्तोष्वग्न्यामग्निमीलायजध्यैः अग्निर्देवाङ्कानत्वमबुधेः विदधे कविरन्तश्चरधिरूत्या अन्नभन्तामन्यके समे ज्ञाग्नेरव्यसावकस्तनूषु संसमेषाम् यदादीराव्याम् विश्वा अर्यो अरादीरितो यच्छन्त्वामुषो नभन्तामन्यके समे अग्ने मन्मानि त्वभ्यङ्गम् घृतम् न जुह्व आसनि स देवेषु प्रतीकिद्धित्वम् शशिपूर्यः शिवो दूतो विवस्वतो नभन्तामन्यके समे ततरग्निर्वयो दधे यथा कृपण्यति ऊर्जाहुजर्वसूनाम् संशयोस्तमयो दधे विश्वस्यै देवहूत्यै नभन्तामन्यके समे सचीकेतसहीयसाग्निश्चित्रेण कर्मणा सहोदासस्वदीनाम् दक्षिणाभिरभिवृतयिनोदीतप्रतीर्या अन्नभन्तामन्यके
अग्निर्जाता देवानामग्निर्वेदमर्तानामपीच्यम् अग्निश्रद्रविनोदा अग्निर्वाराव्योन्मुते स्वाहुतो न वीयसानभम् तामन्यके समे अग्निर्देवेषु संवसु सदिक्षु यज्ञिया स्वा समुदाकाव्या पुरुविश्वम् भूमेव पुष्यति देवो देवेषु यज्ञियो न भन्तामन्यके समे यो अग्निः सप्तमारुषश्रुतो विश्वेषु सिन्धुषु तमागन्मत्रिपस्त्यम् धातुर्दस्युहन्तमग्निम् यज्ञेषु पूर्यम् न भन्तामन्यके समे अग्निस्त्रीणि त्रिधातून्याक्षेति विदः कविः सत्रीङ्गेकादशाङ्गिह यक्षश्च विप्रयश्च नो विप्रो दूतः परिष्कृतो न भन्तामन्यके समे नो अग्न आयुषम् देवेषु भूर्यवस्वरेकनिरज्यसि वामापः परिश्रुतः परीयन्ति स्वसे तपो न भन्तामन्यके समे इन्द्राग्नेयुवम् सुनः सहम् दादासथोदयम् येन दृढा समस्वाभिरुचित्सागिषीमह्यग्निर्वने भवातयन्न भन्तामन्यके समे न हिवाम् भव्रयामहेन्द्रेन्द्रमिज्यजामहे सविष्ठम् तृणान्तरम् स नः कदाचिदर्वदागमदा वाजसातये गमदा मेधसातये न भन्तामन्यके समे कायमध्यम्भराणामिन्द्राग्नीनाधिक्षितः तावुकवित्वना कवीवृच्छमाना सखीयते सन्धीतमस्मृतम् न रामभन्तामन्यके समे अभजत्नवागवदिन्द्राग्नी यशसा गिरा योर्विश्वमिदम् जगदियम् जौः पृथिवीमह्यो उपस्थे बिभृतोपसुरभन्तामन्यके समे ब्रह्माणि न भागवदिन्द्राग्निभ्यामिरज्यता या सप्तबुध्नमन्नवम् जिह्मवारमपोन्नत इन्द्रजीषा नवोजसा न भन्तामन्यके समे अतिवृष्टपुरा नवनद्रतजयेर्वपुष्पितमोजो दासस्य गम्भज अयतदस्य सम्भृतम् अस्मिन्द्रेण विभजेमहि न भन्तामन्यके समे यदिन्द्राग्निजनाजिमे विह्वयम् तेतना गिरा अस्माकेभिर्भयम् सा सह्यामभृतम् यतो मनुष्यतो न भन्तामन्यके समे ज्ञानश्वेतामवोदिवुच्चरादमुपद्युभिः इन्द्राग्न्योरणमुप्रदमुहानायन्ति सिन्धभोजान्सीम् बन्धातमुञ्जताम् न भन्तामन्यके समे पूर्वीष्ट इन्द्रोपमातयः पूर्वीरुतप्रशस्तयः सूनो हिन्वस्य हरिवः अश्वो वीरस्यापृचोजानुसाधनम् तमोधिजो न भन्तामन्यके समे तम्ति सीतासु व्यक्तिभिस्त्वेनम् सत्त्वानमृग्नियम् उदो न चिद्यवोजसा सुष्णस्याण्डानि भेदजिजेषस्वर्वतीरपो न भन्तामन्यके समे तंसि सीतास्वध्वरम् सत्यम् सत्त्वानमृत्वियम् उदो न चिद्यवोहत आण्डा सुष्णस्य भेदत्यजैस्वर्वतीरपो न भन्तामन्यके समे देवेन्द्राग्निभ्याम् पितृवन्नवीयो मन्धा कृपदङ्गिरस्वदवाचि
युधातु नासर्मणापादमस्मान् वयम् स्यामपदयोरयीणाम् अस्माभूषप्रभूतये वरुणायमरुभ्योच्चाविदुष्टारेभ्यः योधीकामानूढानाम् अश्वोराजीवरक्षदिनभन्तामन्यके समे तमूषु समनागिराभिद्रेणाम् समन्माभिः नाभागस्य प्रशस्तिभिर्यः सिन्धूनामुपोदये सप्तस्वसाधुमध्यमो नभन्तामन्यके समे सक्षपः परिणस्वजेन्यो शुश्रो मायया दधे सविश्वम् परिदर्शतः तस्य वेनेरनुव्रतमुषस्तिश्रो अवर्धयन्नभन्तामन्यके समे यः ककुभो निधारयः पृथिव्यामधीदर्शतः समाताः पूर्यम् पदम् तद्वरुणस्य सप्यम् श्रीगोपादिवेद्यो नभन्तामन्यके समे यो धत्ता भुवनानाम् जपुस्राणामभीच्या आवेदनामानि गुह्याः सकमिः काव्याः गुरुरूपम् गौरीव पुष्यति नभन्तामन्यके समे यस्मिन् विश्वानि काव्याः चक्रेणाभिरिव सृजा ऋतम् ज्योतिषपर्यतभृते गावो न संयुजे युजे अस्वान्मयुक्षत नभन्तामन्यके समे य आस्वत्क आसये विश्वाजातान्येषाम् परिहामानिमृषद्वरुणस्य पुरोगजे विश्वे देवा अनुव्रतम् नभन्तामन्यके समे समुद्रो अभीत्यस्तुरोद्यामी परोहतिर्यदासु यजुर्दधे समाया अर्चिना पदास्त्रीणान्नाकमारुहन्नभन्तामन्यके समे यस्य श्वेताविचक्षणा तिस्रो भूमिरदीक्षितः त्रिरुत्तराणि पप्रधुर्वरुणस्य ध्रुवम् सदस्य सप्तानामीरज्यति नभन्तामन्यके समे यश्वेताम् अधीनिर्निजश्चक्रे कृष्णाम् अनुव्रता सदा भूर्यम् मेयस्कम्भेन विरोधसी अजो नद्यामधारयन्नभन्तामन्यके समे अस्तभ्राद्यावसूरो विश्ववेदामीवीतमरिमाणम् पृथिव्याः आसीद्विश्वाभराणि सम्राड्विश्वेत्तानि वरुणस्य व्रतानि एवावन्दस्ववरुणम् बृहन्तम् नमस्याधीरममृतस्य गोपाम् सरः शर्म त्रिवरूतम् वियम् सत्पादम् नोद्यावा पृथिवी उपस्थे इमाम् धियम् शिक्षमाणस्य देवकृतम् दक्षम् वरुणशंसीसाधि ययादिविश्वाः दुरितातरेम सुधर्माणमधिनामम् गृहेम आवाम् ग्रामाणो अश्विनादिभिर्विप्राः अजुच्यवुः नासत्या सोमपीतजेन भन्तामन्यके समे यथा वामत्रीरश्विनागीर्भिर्विप्रो अजो भवीत् नासत्या सोमपीतजेन भन्तामन्यके समे एवामह्वभूतजे यथाहूपन्तमेधीराः नासत्या सोमपीतजेन भन्तामन्यके समे इमे विप्रस्य वेदसोऽग्नेरस्तृतयज्वनः गिरस्तोमासयीरते
अस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनाः विसुष्टुतिम् आलोकाजीवगेदः दिग्मा अग्ने तपद्विषाः तद्भिर्वणाः निवत्सति हरजो धूमके तपो वातजूता उपद्यपि यदम् ते वृथगग्नजाः ये वृथगग्नज जिह्वा तत्समदृक्षत उषसामिव केतवाः कृष्णानजाम् शिवत्सुतः प्रजाने जातवेदतः अग्निर्यद्रोधदिक्षपि दासिनिर्बाणवोषधीर्मत्सदग्निर्नवायति पुनर्यन्तरुणीरपि जिह्वाभिरहनन्नमदच्चिरा व्यञ्जना भवन् अग्निर्वनेषु रोचते अप्स्वग्ने सधिष्ठवसौषधीरनुरुध्यसे गर्भे सञ्जायसे पुनः उदग्नेरवदग्धृतादत्तीरोदगाहूतम् हिंसानम् जुह्वो मुखे उक्षान्नाय वसान्नाय सोमपृष्ठाय वेधसे सोमैर्विधे वाग्नये उदत्पारमसावयमो दर्वरेण्यक्रतो अग्ने समिद्धिरीमहे उदत्वा भृगुवच्छूते मनुष्वरग्नाहुता अङ्गिरस्वद्धवामहे त्वम् ह्यग्ने अग्निना विप्रो विप्रेण संसदा सखा सख्या समिध्यसे सत्त्वम् विप्राय दाशुषे रयिन्दे हि सहस्रिणम् अग्ने वीरवतीमिषम् अग्ने भ्रातः सहस्कृतरोहीतस्वशुचिव्रता इमम् स्तोमम् युषस्व मे उदत्वाग्ने ममस्तुतो भास्राय प्रतिहर्यते योष्ठमङ्गावजिवासत तुभ्यम् ताङ्गिरस्तमविश्वासुक्षितयः पृथक् अग्ने कामाजयेमिरे अग्निम् देभिर्मनीषिणो मेधीरासो विपस्थिताः अध्वसद्याजहिन्विरे तम्बामग्नेषु वाजिनम् तम्बाना अग्ने अध्वरम् वह्निम् होतारमीलते पुरुत्रा हि सर्ङ्गसि विशो विश्वानुप्रभुः समत्सत्वा हवामहे समीरिष्वज आहूतोऽग्निर्विभ्राजते घृतैः इमम् न शृणबद्धवम् तन्त्वा वयम् भवामहे शृण्वन्तम् जातवेदसम् अग्नेघ्नम् तमपद्विषाः दिशाम् राजानमद्भूतमध्यक्षम् धर्मणामिमम् अग्निमीले समुश्रवत् अग्निम् विश्वायुवेपसम्मर्जन्नवाजिनम् हितम् सप्तिम् न वाजयामसि गृह्णान्यपद्विषोदहम् रक्षांसि विश्वः अग्ने दिग्मेन दीदिः यम् द्वाजासयुन्धते मानुष्वरम् गिरस्तम अग्ने समोधिमेव चाह यदग्ने दिविजा अस्य प्सुजा सहस्कृता तम् त्वागेर्भिर्हवामहे तुभ्यम् हेत्तेरनाजिमे विश्वासुक्षितयः पृथक् दासिंहिन्वन्त्यत्रवे ते घेदग्ने स्वाद्योहा विश्वानुचक्षसः तम् तस्याम दुर्गः अग्निम् मन्द्रम् पूरुप्रियम् क्षीरम् पावकशोचिषम् हृद्भिर्मन्त्रेभिरीमहे सत्त्वमग्ने विभावसुसृजन्सु योनरश्मिभिः सर्धन्तमांसि जिघ्नसे
तत्ते सहस्वजीमहे धात्रम् यम् नोपदस्यति त्वरग्नेवाद्यम् वसु समिधाद्यन्दुपस्य घृतैर्बोधयतादीथिम् आस्मिन् हव्यायुहोदन अग्ने स्तोमम् जडस्वमेवर्धस्वानेन मन्मना प्रतिसूक्तानि हर्यणः अग्निम् दूतम् पुरोदधेहजवाहमुपब्रुवे देवान् आसादयादिहा उत्ते बृहन्तो अर्चयः समिधानस्य जीरिवः अग्ने शुक्रासजीरते उपत्वायुगो ओममघृताजीर्यम् दुहर्यत अग्ने हव्याजूषस्वनः मन्त्रम् होतारमृत्विरम् चित्रभानुम् विभावसुम् अग्निमीळे सपुस्रवत् रत्नम् होतारमेभ्यम् जुष्टमग्निम् कविक्रतुम् अध्वराणामभिश्रियम् दृढानो अङ्गिरस्तमेवा हव्यान्यानुषक् अग्ने यज्ञम् न यर्जुधा समिधानपूसम् च शुक्रसोत इहावः चिकित्वाम् दैव्यञ्जनम् चित्रम् घोरारमद्रुहम् धूमकेतुम् विभावसुम् यज्ञानाम् केतुमीमहे अग्ने निपाहिनस्त्वम् प्रतिष्मते परीषदः भिन्धिद्वेषः सहस्कृता अग्निः प्रत्नेन मन्मना शुम्भानस्तन्वा अंस्वाम् कभिर्विप्रेण वावृधे ऊर्जो न पादमाहुवेग्निम् वापकसोदिषम् अस्मिन् यज्ञे स्वध्वरे तनो मित्रमहस्तमग्ने शुक्रेण सोदिषा देवैरासत्सि बर्हिषि यो अग्निम् तन्वो ओदमे देवम् वर्तः स पर्यति तस्मायुद्धीत यद्वसु अग्निर्मूर्धादिवः करोत्पतिः पृथिव्याहयम् अपाम् रेतांसि जिन्वति उदग्नेषु च यस्तव शुक्राभ्राजम् दजीरते अपज्योतीम् षट्चराः ईशीषेवार्यस्यैदात्मस्याग्ने स्वत्पतिः स्त्रोतास्याम् तपसर्माणि वामग्नेव नेषिणस्वामिन्वन्ति चित्तिभिः त्वाम् वर्धन्तु नो गिराः अदब्धस्य स्वधावतो दूतस्य रेफतः सदा अग्ने सख्यम् वृणीमहे अग्निः शुचिव्रततमः कविः शुचीरोचराहूतः उतत्वाधीतजो मम गिरो वर्धन्तु विश्वाः अग्ने सख्यस्य बोधिनः यदग्नेस्यामहम् त्वम् वाघास्या अहम् सृष्टे सत्यादिहासिषाः वसुर्वसूपतिर्हि यमस्यग्ने विभावसुः स्यामते सुमतावपि अग्ने धृतव्रतायते समुद्रादेव सिन्धवः गिरोपाश्रासजीरते युवानम् विश्वम् कविम् विश्वादम् पूर्वेपसम् अग्निम् शुम्भामिमन्मभिः यज्ञानाम् रथ्ये वशम् दिग्मजम् भागवीरवे सोमैरिषे माग्नये अजमग्ने त्वे अपि जनिता भूजुसञ्जा तस्मै पावकमृळय जीरोह्यस्य महद्विप्रोणजाग्रिभिः सदा अग्ने दीतय सिद्ध्यवि पुराग्ने दुरितेभ्यः पुरावृद्रेभ्यः कवे प्रणायुर्वसोदिर
आधाये अग्निमिन्धते स्पृणन्ति बर्हिरानुषगे येषामिन्द्रोजुपासखा बृहन्निदिद्मजेषाम् भूरि सस्तम् पृथुस्वरूः येषामिन्द्रोजुपासखा अयुद्धयद्युधावृतम् सूराजधिसत्त्वभिः येषामिन्द्रोजुपासखा आबुन्दम् वृत्रहादते जातः पृच्छद्विमातरम् अउग्राः केह शृण्विरे प्रतित्वा सवसीव तद्गिरामत्सोमयोधिषत् यस्ते सत्रत्वमाचके उदत्वम् माघवम् शृणयस्ते वष्टिवभक्षितत् यद्वीरयासि वीलुतत् यदाजिञ्जात्या जिगृदिन्द्रस्वस्वयुरुप रथीतमोरथीनाम् विषुविश्वाधिगो वज्रिन् विश्वज्ञथा बृह भवानः सुस्रवस्तमः अस्माकम् सुरथम् पुर इन्द्रः कृणोतु सातले नयम् धूर्वन्ति धूर्तयाः विद्यामते परिद्विहोरम् ते शक्रधावने गमे मेदिन्द्रगोपतः शनैश्चिद्यन्तो अद्रिहोश्वावन्तः सदग्निनाः विवक्षणा अनेहसाः ऊर्ध्वाहिरे दिवे दिवे सहस्राः सुमृताः सदा यदिभ्यो विमङ्घते विद्माहित्वा धनम् जयमिन्द्रगृहादिगारुजम् आधारिणम् यथागयम् प्रगुहन्तित्वा गवेमन्तम् दुधृष्णविन्दवः आत्वा पणिम् यदीमहे यस्ते देवाम् अदासुरिप्रमवर्षमघत्तये तस्य नो वेदाभर इमवुत्वा विचक्षते सखाय इन्द्रसोमिनाः पुष्टावन्तो यथा पशुम् उदत्वा बधिरम् भजम् सुस्मृतरम् नम् सन्तमूकये दूराभिहः वामहे यच्छुश्रूया इमम् भवम् दुर्मर्षम् चक्रियाभूता भवेराभिर्नो अन्तमः यच्छिद्धिते अभिव्यथिर्जगन्वाम् सो अमन्महि गोदायिदिन्द्रबोधिनः आत्वा रम्भन्न जिव्रजोरब्मासवसस्पते पुष्पसित्वा सधस्तः श्रोत्रमिन्द्राः जगाजत पुरुब्रह्माय सत्त्वने न घेर्यम् वृण्वते युधि अभित्वा वृषभासुते सुतम् सृजामि पीकये त्र्यम्बाभ्यसुधीमतम् मात्वा मूलाः विश्वभोमोपहस्वानादभन् मागीम् ब्रह्मद्विषो वनः इहत्वा गोपरीनसा महेमन्तम् तुराधसे सरो गौरो यथा विव जावृत्रः परापति सनानवाचुच्युवे सा संसत्सुप्रवोचत अपिबद्ध्रुवः सुतमिन्द्रः सहस्रबाह्वे अत्रादेधिष्ठपौंस्यम् सत्यम् दत्तुर्वसे यदौ विदानो अह्नबाह्यम् यानक्तुर्वने सवि तरणिम् भोजनानाम् कृतम् वाजस्य गोपतः समानमुप्रशंसिषम् भोक्षणम् न वक्तवबुद्धेषु दुग्ध्यावृधम् इन्द्राम् सोमेशासे यः क्रन्दजद्वियोऽन्यम् त्रिशोकाय गिरिम् पृथुम् गोभ्यो गातुम् निलेरवे यद्दधिरेव नस्य सीमन्तानः प्रेति यक्षसि मातत्करिन्द्रमृगज लभ्रम् विद्धित्वावदः कृतम् शृण्वे अधिक्षमि जिगात्विन्द्रते मनाः
वेदुतासु कीर्तयोऽसन्नुतप्रशस्तयः इन्द्रमृणजासिनः मानयेकस्मिन्नागसीमाद्वयोर्दृषु अधीर्मासूरभूरिषु विभया हित्वावतमुग्रादभिप्रभङ्गिनाः तस्मादहमृतीषः मा सख्यस्सु नमाविदे मा पुत्रस्य प्रभूवसो आवृत्वद्भूतु ते मनाः को मर्या अमीतितः सखा सखायमब्रवीत् जहाको अस्मदीषते एवारे वृषभासुते सिन्धन्भूर्यायः स्वग्नीव निवताचरन् आदजेतावचो युजाहरी गृभ्रे सुभद्रथा यदीम् ब्रह्मभ्ययिद्ददाः जिन्धि विश्वापद्विषः परिबाधो जहीमृधाः वसुस्वार्हम् तदाभर यद्वीराविन्द्रयस्थिरे यत्पर्शाने पराभृतम् वसुस्वार्हम् तदाभर यस्य ते विश्वमानुषो भूरेर्धत्तस्य वेदति वसुस्वार्हम् तदाभर वावदः पुरोवसो भयमिन्द्रप्रणेतः स्मृतिस्थादर्हरीणाम् त्वाम् हि सत्यमद्रिवो विद्मदातारभिषाम् विद्मदातारम् रयीणाम् आयस्य ते महिमानम् सदामूते सदक्रतो येभिर्गृह्णन्ति कालवाः सुनीतो घासमर्चोजम् मरुतो जवर्जवा निग्रः पाञ्जद्रुवः तथा लोको वदस्ववत्सु वीर्यमादित्ययूतये धते सदा राजा पूरुस्पृहाः अवीन्द्रम् दानमीमहे सवधानमभीर्वम् ईशानम् राजयीमहे तस्मिन् योगयो विश्वा अभीरवः सजाः नमावहन्तु सप्तजः पुरूपसुम्मदाय हरजः सुतम् यस्ते मधो वरेण्यो जयिन्द्रवृत्रहन्तमः यादधिश्वा अनृभिर्यः पृतनासु दुष्कराः यो दुष्करो विश्ववारस्रवाय्यो वाजेष्वस्ति तरुता सदस्सविष्ठसमनावसो गहि गमे भगोमरिव्रते गव्योषुणो यथा पुराश्वयोतरसया परिभस्य महामः नहिते सूरराधसोऽन्तम् विन्दामि सत्रा तदस्यानो मघवनूतिरद्रिबोधियोपाजेभिरावित यरुष्वस्राभयत्सखा विश्वेत्सवेदनीमा पुरुष्टुतः तम् विश्वे मानुषा युगेन्द्रम् भवन्ते तभिषम् यतश्रूतः तन्नो वाजेष्वविदापुरोगसः पुरस्थाता मघवा वृत्रः भूवत् अभिवो वीरमन्दसोमदेरुगाय गिरा महाविचेतसम् इन्द्रम् नामश्रुत्यम् साकिनम् वचो यथा दधीरेग्नस्तन्वे दधिर्वसु दधिर्वाजेषु पुरुहूतपादिनम् नूनमथ विश्वे रामिरज्यन्तम् वसूनाम् दाधह्वान्तम् दिघस्य वक्पसः निर्वयसो नूनमध्यथ मघसु गो अलभिषेस्तवामहे मीरुषे अरङ्गमाय यज्ञे यज्ञेभिर्भिर्विश्वामनुदानि यक्षधिकाये त्वा नमसा गिरा ये वायम् ते अज्ञाभिर्गिरीणाम् श्रुभिरेषाम् यज्ञम् विश्वणीनाम् शृण्वन्तु विश्वणीनाम् प्राध्वरे
अभङ्गम् दुर्मतीनामिन्द्रसभिष्टाभरा यजिमस्मभ्यम् युज्यम् चोदयन्मते ज्येष्ठम् चोदयन्मते सनीतः सुसरितरुग्रचित्रते तिष्ठसोनृता रासः सम्राट्सहूरिम् सहन्तम् भुज्यम् वाजेषूर्यम् आसरे तुलयीवदाम् अदेवः पूर्तमादरे यथा चिद्वसो अस्य पृथस्रवसिकानीते येष्यायुष्यादरे यष्टिम् सहस्राश्वस्यायुधासनमुष्ट्राणाम् विंशतिम् सदा दशस्यावीनाम् शतादशत्यारुषीणाम् दशगवान् सहस्रा दशस्यावारुधद्राजो वीतवारास आसवाः मध्वानेमिन्दिवामृतुः दानासः पृथस्रवासः कानीतस्य सुराधसः रथम् हिरण्ययम् तधन्वम् विष्टः सूर्याभूद्वर्षिष्टमकृतस्रवाः आनो वायो महेरणे जाहिमखाजपाजसे वयम् हिते च कृमा भूरि दावने सत्यश्चिन्महि दावने यो अश्वेभिर्वहते वस्त्रवस्रास्त्रिसप्तसप्ततीनाम् येभिः सोमेभिः सोमसुद्भिः सोमपाहाराय शुक्रभूतवाः योगमन्त्रीदुत्मनामम् तच्चित्रम् धावने अरट्वे अक्षेदगुणे सुकृतानि सुकृतराजसुक्रतुः उदच्छे एवपूषियस्वराधुवाजो घृतस्नाः अश्वेषितम् प्रदेशितम् सुमेषितम् राज्भदधिकन्नुतत् अथ प्रियमीषिराज षष्टिम् सहस्रासनम् अस्वानामिन्नवृष्णाम् गावो न यूतमुपजन्ति भद्रजमुपमायन्ति भद्रजः अधयश्चारथे गणे शतमुष्टाम् अचिक्रदत् अधश्वित्ने विंशतिम् सदा सनम् दासे बल्भूते विप्रस्तरुक्षादधे ये देवायविवेजनामदन्दीन्द्रगोपामदम् देवगोपाः अधस्यायोषणामही प्रतीजीवसमस्यम् अधीरुक्माविनीयते महीमो महतामभो वरुणमित्रदासुषे यमादित्या अभिद्रुहो रक्षधाने मघम् न सदनेहसो बभूतयः सुभूतयो बभूतयाः विदाहे वा अघानामादित्यासो अपाकृतिम् रक्षावजोजसो परिव्या अस्मे सम्मयच्छता नेहसो बभूतयः सुभूतयो बभूतयाः या अस्मे अधिसम्मतत्पक्षावजोनयम् तन विश्वानि विश्ववेदसो बभूत्यामनामहे नेहसो बभूतयः सुभूतयो बभूतयाः यस्मारासरक्षयम् जीवातुम् च प्रचेदसः मनो विश्वस्य घेधिमादित्यारायीसते नेहसो बभूतयः सुभूतयो बभूतयाः परिणमोरजङ्घा दुर्गाणि रथ्यो यथा श्यामेन्द्रस्य धर्मन्नादित्यानामुतापस्य नेहसो बभूतयः सुभूतयो बभूतयाः परिह्वते धनाजनो युष्मादत्तस्य वायति देवादभ्रमासभोजमादित्या अधेतना नेहसो बभूतयः सुभूतयो बभूतयाः न तम् दिग्मम् सरत्यजो नद्रासदधिकम् गुरु
यस्माहुसर्म सप्रसादित्यासो पराध्वमनेहसो बभूतयः सुभूतयो बभूतयाः युष्मे देवाविष्मसि युध्यम् जयिवर्मसु यूयम् महो नयेन सो यूयमर्भादुष्यतानेहसो बभूतयः सुभूतयो बभूतयाः अजीजन्नपुरुष्यत्वतीतिशर्म यच्छतु मातामित्रस्य रेवतोर्जम् नो वरुणस्य चानेहसो बभूतयः सुभूतयो बभूतयाः यद्देवाः शर्म शरणम् यद्भद्रम् यदनातुरम् विभाजयद्वरूच्या अन्तदस्मासु प्रियम् तरानेहसो बभूतयः सुभूतयो बभूतयाः आदित्याः बहित्यथाधिकूलादिवस्पसाः तीर्थमर्वतो यथानूनो नेषधा सुगमनेहसो बभूतयः सुभूतयो बभूतयाः नेह भद्रम् रक्षस्विनेहाभयैनोपयाभूता गवेच भद्रम् धेनवे वीराय दस्रवस्वरे नेहसो बभूतयः सुभूतयो बभूतयाः यदाभिर्यदपीत्या अन्देवासो अस्ति दुष्कृतम् ऋतेरद्विश्रभाप्यारे अस्मद्दधातनानेहसो बभूतयः सुभूतयो बभूतयाः यजच्छकोषो दुष्वाभ्यम् यच्छास्मे दुहितर्दिवः ऋताय तद्विभावर्याप्याय परावः नेहसो बभूतयः सुभूतयो बभूतयाः निष्कम्भाघाग्नवते सृजम् वाविहितर्दिवः ऋते दुष्वाभ्यम् सर्वमाप्ते परिदद्मस्य नेहसो बभूतयः सुभूतयो बभूतयाः तदन्नायतमसेतम् भागमुपसेतुषे हृदाय तद्भिदाय चोषो दुष्वप्न्यम् वहानेहसो बभूतयः सुभूतयो बभूतयाः यथा कलाम् यथा सभम् यथा ऋणम् संनयामसि एवा दुष्वप्न्यम् सर्वमाप्ये संनयामस्य नेहसो बभूतयः सुभूतयो बभूतयाः अधैष्माद्यासनामचा भूमानागसो भयम् उषो यस्माद्दुष्वप्न्यादभैष्मा भगदुच्छत्वनेहसो बभूतयः सुभूतयो बभूतयाः स्वादोरभक्षिवयसस्सु मेधा स्वाद्यो वरिवो वित्तरस्य विश्वेयम् देवा उतमत्तासो मधुब्रुवन्तो अभिसञ्चरन्ति अन्तश्च प्राग अतिर्भवास्य वयाताहरसो दीर्घस्य इन्द्रविन्द्रस्य सख्यम् योषारस्रौष्ठीः वधुरमनुराजगध्याः अपामसोममृता अभूमागन् मज्ज्योतिरवीरामदेवान् किम् नो नमस्मान् कृणभदराजिः किमुदोर्तिरमृतमर्त्यस्य सम्नो भवहृदा वीरयिन्दो विदेव सोमसूनवे सुसेवाः सखेव सख्यपुरुषम् सधीरः प्रणाजुर्जीवसे सोमतालीः इमे मा पीता यशस पुरुषवो रथम् न गावः समनाः पर्वसु हेमा रक्षन्तु विश्वरश्चरित्रादुदमाश्रामाद्यवयन्तिन्दवः अग्निम् नमामधिकम् सन्धिदीपः प्रचक्षयगृणीपस्य सोनः अथाहि ते मदासो ममन्ये देवाङ्गीव प्रचरा पुष्टिमच्छ इषिरेण ते मनसा सुतस्य भक्षीमहि मित्रस्येव राजः सोमराजन् प्रणायूंषिताहीरः
सूर्यो वासराणि सोमराजन् मृडजनान स्वस्ति तवस्मसि व्रत्या आस्तस्य विद्धि अलद्विदक्षबुधमन्युरिन्दो मानो अर्योनुकामम् परादाः संहिनस्तन्वः सोमगोपारात्रे गात्रे निषसत्थाः नृचक्षाः यत्ते वयम् प्रविनामव्रतानि सनो मृडसुषकाले भवस्याः ऋतूतरे न शक्या सते ययो मानरिष्येद्धर्यस्वपीतः अयम् न सोमान्यथा यस्मे तस्मादिन्द्रम् प्रतिरमेम्यायुः अपत्या अस्तुरमीरामी वारिरत्र सन्तमीषी चीरभैषुः आसो अस्माकम् नयत्र प्रतिरन्तायुः यो न इन्दुः पितरो हृत्सुवीरो मत्यो मत्याङ्गाभिवेश तस्मै सोमाय हविषा विधेम मृळीके अस्य सुमतौ स्याम त्वम् सोमपितृभिः संविधानोऽनुद्या वा पृथिवी आतदन्ध तस्मै त इन्द्रो हविषा विधेम वयम् स्याम पतयोरयीनाम् आरो देवा अधिवोचता नो मानो निद्रायीशतमोदजल्पीः वयम् सोमस्य विश्वः प्रियासः सुवीरासो विरतमावदेम त्वन्नस्तोम विश्वतोपयोधास्त्वम् सुप्रियावीशानिचक्षाः त्वन्नयितभूतिभिः सजोषाः पाहि पश्चादाधुतवाः पुरस्तात् अभिप्रवः सुराधसमिन्द्रमत्ययथाभिधे योजऋभ्यो मघवाः पुरोवसुः सहस्रेण शिक्षति सुधानीकेव प्रतीकादिनजाहन्ति वृत्राणि दासुषे गिरेरिव प्रसाः अस्य बिन्विरे तत्राणि पुरुभोजसः आत्वा सुदास इन्द्रभोमदारयन्द्रगिर्वणः आपो न वज्रिन्नन्दोक्या अंसरः पृणन्ति सूरराधसे अनेहसम् प्रतरणम् विवक्षणम् मध्वस्वादिष्टमीम् पिब आयथा मन्दसानः किरासि न प्रक्षुद्रे भत्मनाः धृषत् आनस्तोममुपद्रवद्धियानो अश्वो न सोदृभिः गङ्गे स्वधावन् स्वदयन्ति धेन वैन्द्रगङ्गेषु रातजाः उग्रम् न वीरम् न मनसोपसेदिम विभूतिमक्षीतावसुम् उद्रीव वज्रिम् न वतो न सिञ्चतेऽक्षरम् तीन्द्रधीतयाः यद्धनूनम् यद्वा यज्ञे यद्वा पृथिव्यामधि अतो नो यज्ञमासुभिर्महेमत उग्रेभिरागहि अजिरासो हरयो येत आसवो वाताजिवप्रसक्षिणाः येभिरपत्यम् मनुषः परीयसे येभिर्विश्वाम् स्वदृशे एतावतस्तलीमह इन्द्रसुम्नस्य गोमतः यथा प्रावो मघवन्मेध्यादिथिम् यथा नीपादिथिम् धने यथा कण्वे मघवन् रजतस्य वियथा भक्तेदसव्रजे यथा गोधर्ये असनो विश्वरेन्द्रगो मद्धिरण्यमदल् प्रसुश्रुतम् सुराधसमर्च शक्रमभिष्टये यस्त्वम् वतेस्तु वते काम्यम् वसु सहस्रेणेवम् गते सदानीकाहेतयो अस्य दुष्करा इन्द्रस्य समिषो महीः
गिरिर्न भुज्मा मघवत्सु पिन्वते यदीम् सुता अमन्दिषुः यदीम् सुता स इन्द्रवोभिप्रियममन्दिषुः आपो नधाजिसवनम् महावसो दुघाजिवोपदाजुषे अनेकसम् मोहवमानमूतये मध्वाक्षरम् दिधीतयाः आत्वावसोहवमानास इन्द्रभगुपस्तोत्रेषु दधिरे आमस्वो मे स्वध्वरईजानो अत्यो नतोषधे जन्दे सुदाभान्सुरम् दिगोर्तयः पौरेशनन्दयसे हवम् रवीरमुग्रम् विवीचिम् धनस्पृतम् विभूतिम् राजसो महः पुत्रीव वज्रिन्नवलो वसुत्वना सदापि वेददासुषे यद्धनूनम् परापति यद्वा पृथिव्याम् दिवि जानयिन्द्रहरिभिर्महेमतरिष्वरिष्वेभिरागहि रचिराजो येते अश्रिधवो जो वादस्य विप्रादि येभिर्निदस्य मनुडो निघोरयो येभिस्वः परीयसे एतावदस्ते वसो विद्यामसूरनव्यसः यथा प्रभजेत सङ्कृत्वे धने यथा वसन्दसव्रजे यथा गन्धे मघवन्मेधे अध्वरे दीर्घनीचेतमूनसि यथा गोसर्ये असीषासो अद्रिवो मयि गोत्रम् हरिश्रियम् यथा मनौ साम्बरणौ सोममिन्द्रापीवस्सुतम् नीपादिशौ मघवन्मेध्यादिशौ पुष्टिगौ सृष्टिगौ सचाः पार्षद्वानः प्रस्कन्वम् समासादयच्छयानम् दिव्यमुद्धीतम् सहस्राण्यशिरा सर्गवामृषिस्तोतोदस्य वेवृकाः जगुप्तेभिर्न विन्दते चिकिज्जरीषिचोदनः इन्द्रम् तमुच्छावदनव्यस्य मत्यरिष्यम् तम् न भोजसे यस्मा अर्कम् सप्तशीर्घाणमानृचस्तृधातुमुत्तमे पदे सत्त्वी इमा विश्वा भुवनानि विक्रददादिज्यनिष्ठपुंस्यम् यो नो दारावसूनामिन्द्रम् तम् भूमहे वयम् विद्वाह्यस्य सुमतिम् नवीयसीम् गमे मगोपतिव्रजे यस्मै त्वम् वसो दानाय शिक्षसि स राजस्पोषमश्नुते अन्वा वयम् मघवन्निन्द्रगिर्वणः सुतावम् दोहवामहे कदाचनस्तरीरसिनेन्द्रसश्चसि दासुषे उभोपेन्नुमघवन् भूजयिन्नुते दानम् देवस्य पृच्छते प्रयो न रक्षे अभ्योजसाकृतिम् वदैः सुष्णम् निघोषयन् यदेतस्तम् भेत्प्रथयम् नमोऽन्दिगमादिज्यनिष्ठपार्थिवः यस्यायम् विश्वार्यो दासस्येव धिपादिः तिरश्चिदर्येरुषमेव वीरभिरुद्धेत् स्वज्यते रयिः सुरण्यवो मधुमन्दम् कृतस्तुरमिप्रासो अर्कमारुः अस्मे जयपप्रधे वृष्ण्यम् तपोस्मे सुबालास इन्द्रवः यथा मनौ विभस्वति सोमम् सक्राभिवस्सुतम् यथा धृते छन्द इन्द्रजोषस्यायौ मादयसे सचाः ऋषद्धेमेष्ये मादरिष्वनेन्द्रसुभाने अमन्दथाः यथा सोमन्दससि प्रेतसोऽन्ये स्यूमरस्मावृजूनसि यमुक्त्या केवला दधेयः सोमम् धृषिकापीपत् तस्मै कृष्णश्रीणीपदरापि चक्रम उपमित्रस्य धर्मभिः
यस्य त्वमिन्द्रस्तोमेषु चाकनो वाजे वाजिम् सकृतो तन्वाभयम् सुजुघामिव गोदुहो जुहोमसि श्रवस्य वाह यो नो जातासनः पितामहान् उग्रजीशानकृत् अजामन्नुग्रो मघवा पुरोपसर्गोरस्वस्य प्रधातुमः तस्मै त्वम् वसोदानायमुम्भसेतराजस्फोटमिन्वति वसूजवो वसुपतिम् सरक्रतुम् स्तोमैरिन्द्रम् हवामहे प्रयुच्छुभे जन्मनि तुरीयादित्यहवनन्तयेन्द्रियमातस्थावदनम् दिवि तस्मै त्वम् भगवन्निन्द्रगर्वणः शिक्षो शिक्षसि आशुषे अस्माकम् गिरामुतरुष्टुतिम्बशोकम् भवच्छृणुधीहवम् अस्ताविमन्मपूर्व्यम् ब्रह्मेन्द्रायवोचत पूर्वेर्गतस्य बृहतीरानूरस्तोतुर्मेधाः सृक्षत समिन्द्रो राजो बृहतीरधूनुतसम् क्षोणीसमुसूर्यम् संशुक्रासुजायस्रङ्गवाशिरः सोमागिन्द्रवमन्दिरो उपमन्वामघोनाम् ज्येष्ठम् च वृषभाणाम् ऊर्भित्तमम् मघवन्निन्द्रगोपितमीशानम् राजयीमहे च आयुम् पुत्समसि धिग्मद्रजो वावृधानो दिवे दिवे तम् वा भयम् हर्यस्वम् सरक्रतुम् वाजयन्तो हवामहे आनो विश्वेषाम् प्रसंवद्भस्सिञ्जन्त्वद्रयः ये परापति सुन्विरेचनेष्वाये अर्वापतीन्दवः विश्वाद्वेषांसि जहितावता कृधि विश्वे सन्वन्त्वा वसु श्रीष्ठे मदिरासो अंसभो यत्रासो वस्य तृम्पसि इन्द्रनेदीयजेदीः मितमेधाभिरूतिभिः आसन्तमसन्तमाभिरभिष्टिभिरास्वाते स्वाभिभिः आदितुरम् सत्त्वादिम् विश्वदर्शनिम् कृधिप्रदा स्वाभगम् प्रसूतिरासतीभिर्जेतभुक्तिनः कृतम् पुनरानुषगे यस्ते साधिष्ठोपसेते स्यामभरेषु ते वयम् होत्राभिरुतदेवभूतिभिः सवांसो मनामहे अहम् गिते हरिभो ब्रह्मवाजयुरादिम् यामि सरोदिभिः स्वामिदेवतममे समस्वयुर्गव्युरग्रे मसीनाम् एतत्त इन्द्रवीर्यम् येभ्यर्गृह्णन्ति कारवाः ते स्तोभम् तूर्जमावन्घृतस्तुतम् पौरासो नक्षम् धीतिभिः नक्षम् त इन्द्रमवसे सुकृत्ययादेषाम् सुतेषु मन्दसे यथा संवर्ते अमदो यथा गृहदेवास्मे इन्द्रमत्स्व आनो विश्वे सजोषसो देवासो ग्रन्थनोपनः वसवो रुद्रा अपसेनागमन् शृण्वन्तु मरुतो भवम् पूजा विष्णुर्भवनम् मे सरस्वत्यवन्तु सप्तसिन्धवः आपो वातः पर्वतासो वनस्पतिः शृणोतु पृथिवीभवम् यदिन्द्रराजो अस्ति ते माघो नम् मघवत्तम तेन नो बोधिसभाज्यो वृधे भवो दानाय वृत्रहन् आजीपते नृपते त्वमिद्धि नो वाजावक्षिसुक्रतो वीतिहोत्राभिरुतदेववीतिभिः सवांसो विशृण्विरे
सन्दिह्यार्यासिरयिन्द्रायुर्जनानाम् अस्मान्नक्षस्वमघवन्नुपावसे दुःखस्व विप्युषीमिषम् अजन्त इन्द्रस्तोमेभिर्विधेमत्वमस्माकम् सदक्रतो महिस्तूर्णम् सजम् राधो अह्रजम् प्रस्कण्वाजनितोषय भूरिन्द्रशरीरा अम्बेक्ष्यमभ्याजति राधस्तेदस्य वेवृका सदम् श्वेतास भुक्षणो दिविकारो न रोचन्ते मह्नादिमन्नदस्तभुः सदम् वेणो सदम् सुरः सदम् धर्माणि म्लातानि सदम् मे बल्भजस्तु कारुषीणाम् चतुःशतम् देवास्थकान्वाजनावयो वयो विचरन्तः अश्वासो न चङ्क्रमत आदित्साप्तस्य दर्किरन्मानूनस्य महिस्रवाः श्यावीरजिद्वरन्वरश्चक्षुषा च न संवसे प्रतिदेदस्य वेवृकराधो अदर्शह्रयम् यौर्न प्राचीनासवाः दशमह्यम् बौधक्रतः सहस्रादस्य वेवृकाः नित्याद्रायो अमम्भत शतम् मे गर्दभानाम् शतमूर्णावतीनाम् शतम् दासातिसृजराः तत्र अभिप्राणीयतभूतक्रता दैव्यका अश्वानामिन्नभूत्याम् अदेत्यग्निश्चिकिरुर्भव्यवात्सुमद्रसः अग्निः शुक्रेण ज्योतिषा बृहत्सूरो अरोचत दिविसूर्यो अरोचत युवम् देवाक्रतुना पूर्जेण युक्तारथेन कविहङ्गत्रा आगच्छतम् नासत्यासचीभिरिदम् तृतीयम् सवनम् विपातः युवाम् देवास्त्रज एकादशादः सत्याः सत्यस्य पुरस्तात् अस्माकम् यज्ञम् सवनम् जुषाणापादम् सोममश्विनामीत्यग्नि अनायम् तदश्विना कृतम् वाम् वृषभो दिवो रजसः पृथिव्याः सहस्रम् संसाकुतयेकविष्टौ सर्वान् चित्ताङ्गुपजाताभिबध्यै अजलम् वाम् भागो निहितो यजत्रे गिरो नासत्योपजातम् विपथम् सोमम् मधुमन्तमस्मे प्रदाश्वाम् समवतम् सचीभिः यमृत्विजो बहुधा कल्पयम् तस्सो यज्ञमिमम् वहन्ति यो अनुचारो ब्राह्मणो युक्तासीत्तास्वित्तत्रयमानस्य संवित् एक एवाग्निर्बहुधा समिद्धये सूर्यो विश्वमनप्रभूतः एकैवोषा सर्वादिनम् विभात्येकम् वा दिनम् विबभूवसमम् ज्योतिष्मन्तम् वेदुमन्तम् त्रिचक्रम् सुखम् रथम् सुषदम् भूरिवारम् चित्रामघायस्य योगेऽधिजज्ञेतम् वाहम् भुवे अतिरिक्तम् विबध्यै इमानि वाम् भागजेयानि विश्रज इन्द्राः वरुणा प्रमहे सुतेषु वाम् यज्ञे यज्ञे हसवनाभुरण्यसो यत्सुम्भते यजमानाय शिक्षतः निष्विध्वरीरोषधीरापहास्तामिन्द्राः वरुणा महिमानमासत यासिस्वदूरदरसः पारे अध्वरो जगोः शत्रुर्न किरादे भवोघते
सत्यम् तदिन्द्रावरुणाघृतस्य वामध्वपूर्णिम् दुहते सप्तवाणीः ताभिर्दास्वाम् च ममतम् बृहस्पतीयो वामदभ्यो अभिपाति चित्तिभिः घृतपृषः सौम्याजीरनवः सप्तस्वसारस्वरनघृतस्य याः वामिन्द्रावरुणाघृतस्तु हस्ताभिर्धत्तम् यजमानाय शिक्षतम् अवोचामहरे सौभगाय सत्यम् एषाभ्याम् महिमानमिन्द्रियम् अस्मान् श्रीन्द्रावरुणाघृतस्तुभिस्ताप्तेभिरवतम् बृहस्पती इन्द्रावरुणाय घृषिभ्यो मनीषाम् पातो मतिम् श्रुतमदत्तमग्रे यानि स्थानान्यसृजम् तदीरा यज्ञम् तम् बालास्तपसाभ्यवश्यम् इन्द्रावरुणासौमरसमृप्तम् राजस्पोषम् यजमानेषु धत्तम् प्रजाम् पुष्टिम् भूतिमस्मासु धत्तम् दीर्घायुत्वाय प्रतिरतनायुः अग्नायाह्यग्निभिर्भूतारन्त्वा वृणीमहे आत्मानप्रजता हविष्मतीयिष्टम् बलिरासदे अच्छाहित्वा सहससूनो अङ्गिरसृतस्तरम् जध्वरे ऊर्जोनपादम् घृतके समीमहेऽग्निम् यज्ञेषु पूर्यम् अग्ने कविर्वेदासि होता पावकयक्ष्याः अग्रोजिजुष्टो अध्वरेष्वीढ्यो वित्रेभिः शुक्रमन्नाभिः अद्रो घमावहो सरोजविष्टदेवानायस्वरीकजये अभिप्रजाम् शिशुधितावसो गहिमन्दस्वधीतिभिर्हितः त्वमित्सप्रसा अस्यग्ने त्रातर्वृतस्कविः ताम् विप्रासस्वनिहानदीदिभाविवासन्ति वेधसाः सोदासोजष्टदीधिषेमयोगास्वस्तोत्रे महाङ्गासि देवानाम् सर्वन्मम सन्तु सूरजः सत्रूढाः स्वग्नयाः यथा चिद्वृद्धमदसमग्ने संशूर्वशिक्षमि देवादहमित्रमहोजो अस्मद्दृग्गुर्मन्मागच्छवेनजि मानो मत्तायर्गुरे रक्षस्विने माघवम् सायवीरनः अस्रे रग्भिस्तरणिभिर्यविष्टशिवेभिः पाहि पायुभिः पाहिनो अग्रयेकया पायु उतद्वितीयया पाहि गीर्भिस्तिसृभिरूर्जाम् पदे पाहि च दसृभिर्वसो पाहि विश्वस्माद्गणकरसोहराभ्नः प्रस्पमादे शृणोव स्वामिद्धिने तिष्ठम् देवनादय आपिम् नक्षामहे हृदये आनो अग्नेवयो बृहम् ऋजम् पावकसमम् स्वयम् स्वाचन उपमाते पुरस्पृहम् स्वीति स्वजसस्तरम् येन वंसामृतनासुभक्तस्तरम् तो अर्य आदिशाः सत्त्वनो वधप्रजसा सजीवसो जिन्वाधियो वसुविदाः नो वृषभोजसाग्निशृङ्गेत विद्वत् दिग्मास्य नवो न प्रतिगृहे सुजम्भस्सह सोऽयोः न हि ते अग्ने वृषभ प्रतिगृहे जम्भासो यद्वितिष्ठते सत्त्वन्नो होतसृहूतम् हविष्विधिवम् स्वानो वाजापुरु सेठेमनेवामतासैन्धरे अतन्द्रो हव्यावहसि हविष्कृतादिद्देवेषु राजसि
सप्तहोतारस्तमिदेवयेत्वाग्नेः सुत्यजमह्रजम् भिनस्य द्रिम् तपसा विशोचिषा प्राग्नेः दृष्टजनाङ्गति अग्निमग्निम् वो अध्रीगुम् भुवेम वृत्तबर्हिरः अग्निम् विरप्रजतस्वश्वयेष्वाहोनारञ्जर्षणीनाम् एते धर्मम् सजतेषु ब्राह्मण्यग्ने तुभ्यम् जिगित्वः षण्णया नः पुरूपमाभरमाजम् नेदिष्टमूदरे अग्ने दरीतर्विष्पदिस्ते पानो देव रक्षसाः अप्रोषिवान् गृहवरिर्महाङ्कसि दिवस्पायुर्दूरो नयोः मानो रक्षावेसीदाघिणीव सोमाजातुर्जातुमावताम् परोगम्योच्चरी रामरक्षुधमग्ने सेधरक्षस्विनाः उभयम् शृणवच्चन इन्द्रो अर्वादितम् वचाः सत्राच्च भगवासोमरीतये धिया सविष्ठागमत् तम् विस्वराजम् वृषभन्तमोजसे धिरणे निष्ठदक्षतोः उतोपमानाम् प्रथमो निरीदसितोमकामम् हि देवनाः आव्रीडस्त्वपुरूवसो सुतस्येन्द्रान्धसः विद्वाहित्वा हरिवः पृत्सुधा सहिमधृष्टम् दिग्धधृष्वणिम् अप्रामिदत्यमघवन्तदेशदिन्द्रक्रत्वाजसावसाः यदेव वाजम् तमसि प्रिन्नवसा वक्षूषिलितन्तो अद्रिवः ूषदीपरैन्द्रविश्वाभिरूतिभिः भगन्महित्वा यशनम् वसुरिगमनोऽसुररामसि पौरो अश्वस्य पुरुकृद्गवामस्युत्सो देवहिरण्यजाः न गिर्जिदानम् परिमद्धिषद्वेदद्यामि तदाभर तम् चेहिचेदवेविदा भगम् वसुत्तये उद्वावृढस्त्वमघवन्यभिष्टय बुधिन्द्रास्त्वमिष्टये त्वम् पुरो सहस्राणि शतानि च यूथादानाय मम्भसे आपूरम् धनम् च गृहविप्रवचनैन्द्राङ्गायन्तो वसे अविप्रो वाजतविधद्विप्रो वेन्द्रदेवताः सप्रभामम् दत्त्वाय सक्रतो प्राजामन्यो अहंसा उग्रबाहुम् रक्षकृत्वा पुरन्दरो यदि मे शृणबद्धवम् वसूयवो वसुपतिम् सदक्रतुम् सोमैरिनम् हवामहे न पापासो हनामहे नारायासो न जल्घवः यदिन्वेन्द्रम् मृगाणम् सुधा सुते सहाजम् गृणवामहै उग्रम् जूयद्भन्द्रासुधादयमदाभ्यम् वेदाभ्यम् चित्सहितारसीतमो बालिनम् जमिदूनसत् यदयन्द्रभयामहे ततो नो अभयम् गृहि अघवम् छग्धितवदन्न भूतिभिर्विद्विषो विबृधोरिः त्वम् हि राधस्पते राधसो महः क्षयस्यासि विधतः तन्वा वयम् अघवन्निन्द्रगर्वणः सुतामन्दो हवामहे चन्द्रस्परुतवृत्रः परस्पानो वरेण्यः सनो रक्षितश्चरमम् समध्यमम् समस्तात्पादुनः पुरः कन्नः पश्चादधरादुतरादुधैन्द्रैवाहि विश्वराः आरे अस्मत्त्रीणि हि देव्यम् भजमारे हेतीरदेवीः अद्यास्वस्वयम् भद्रास्वपरेशनः
विश्वाजनो जरित्रेन् सत्त्वते अहादिवानक्तम् च रक्षिणः भङ्गीसूरो भगवा दुवीमघस्तम् विष्णो वीर्यायकम् उभते बाहूर्षणाशरक्रतोर्यावज्रनम् विमिक्षतुः अस्मावस्तुतिम् भरतायज्योषधि उक्थैरिन्द्रस्य माहीनम् वयो बद्धम् सोमिनो भद्रा इन्द्रस्य राजयाः अयुजो असमो गृहिरेण कृष्टीरजास्याः पूर्वीरतिप्रभावृधे विश्वाजातान्योजसा भद्रा इन्द्रस्य राजयाः अगीतेन चिदर्वदाजीरदानुशिशासति प्रवाच्यमिन्द्रदत्तव वीर्याभिकरिष्यतो भद्रा इन्द्रस्य राजयाः आयाहि प्रणवामद इन्द्रब्रह्माणिवर्धना येभिः सविष्टजातनो भद्रमिहस्रवस्य ते भद्रा इन्द्रस्य राजयाः दृढतश्चिदृढन्मनः कृणोषीन्द्रयत्वम् तीव्रैः सोमैः सपर्यतो नोभिः प्रतिभूषतो भद्रा इन्द्रस्य राजयाः अवदष्टहरीषमो मदाम् इव मानुषः जुष्टीरक्षस्य गोमिनः सखायम् कृणुते युनम् भद्रा इन्द्रस्य राजयाः विश्वेन इन्द्रवीर्यम् देवानुकृतम् ददुः भुवो विश्वस्य गोपादिः पुरुष्कृत भद्रा इन्द्रस्य राजयाः गृणेतदिन्द्रते सवभुपम् देवतातये यद्धन्ति वृत्रमूजसा सजीपते भद्रा इन्द्रस्य राजयाः समानेव वपुष्यतः कृणवन्मानुषायुगा विशेषदिन्द्रश्चेतनमधसुतो भद्रा इन्द्रस्य राजयाः उज्जातमिन्द्रते सवभूत्वामुतवकृतम् भूरि गो भूरि वावृतमघमन्तवसर्मणि भद्रा इन्द्रस्य राजयाः अहम् च त्वम् च वृत्रहन् संयुज्यावधनिभ्या राजीवाचीदद्रिवो नूनौ शूरमंसरे भद्रा इन्द्रस्य राजयाः सत्यमिद्वाभूतम् वयमिन्द्रम् सवामनागृतम् महान्वसुन्वरो वरो भूरिज्योतिम् श्रिसुन्वरो भद्रा इन्द्रस्य राजयाः सपूज्यो महानाम् वेनः क्रतुभिरानजे यस्य द्वारा मनुष्विता देवेषु धिया आनये दिवो मानम् नोत्सदन् सोमवृष्टासो अग्रजः उक्था ब्रह्मजनम् स्याः स विद्वान् अङ्गीरोग्यैन्द्रोगाः वृणोदप सुषेदस्य वंस्यम् स प्रत्नः कविर्दध इन्द्रो भागस्य भक्षणीः शिवो अर्कस्य होमन्यस्मात्रा गन्तवसे आदूर्णुते अनुक्रतम् स्वाहा परस्य यज्ञवः स्वात्रमर्कानुषरेन्द्रगोत्रस्य दामने इन्द्रे विश्वानि वीर्याः कृतानि कत्वानि च यमर्काद्भरम् विदुः यत्पाञ्चजन्यजाभिरेन्द्रे घोषा असृक्षर अस्त्रीणाद्बर्हणाः विभो ओर्जोमानस्य सक्षयाः इयमूते अनुष्टुतिश्च गृहेतानि पुंस्याः प्रावश्चक्रस्य वर्तनिम् अस्य वृष्णो द्योतनभुरुक्रमिष्टजीवसे यभन्नपश्वाददे तद्दधानाः पश्यवो युष्माभिर्दक्षपितरः स्याममरुत्वतो वृधे बृहद्विया यथाम् नरिक्वभिः शूरनो नमः
येषामेन्द्रत्वया अस्मे रुद्रमेहनावर्वरासो वृत्रहत्येभरभूतौ सजोषाः यः संसदे स्तुवते धायि भद्र इन्द्रज्येष्ठा अस्माकमन्तु देवाः उत्वा वन्दन्तु स्तोमाः कृष्णराधो अद्रिवः अवब्रह्मद्विषो जहि पदापणीन्द्रराधसो निबाधस्व महाङ्गसि न हि त्वा कश्चन प्रति सुतानामिन्द्रत्वमसूतानाम् त्वम् राजा जनानाम् ये हि प्रेहिक्षयो दिव्याः आघोषम् जर्षणीनाम् ओभे वृणासि रोदसि स्वयम् चित्पर्वतम् गिरिम् सतवन्तम् सहस्रणम् विस्तोतृभ्योरुरोजिथ वजमुत्वादिवासुते वजम् न त्वम् हवामहे अस्माकम् काममावृण अस्य वृषभो युवातु विग्रीवो अनानतः ब्रह्माकस्तम् स पर्यति कस्य स्वित्सवनम् वृषाजुष्वाम् अवगच्छति इन्द्रम् कवुस्विताचरे अन्ते दानाशक्षवृत्रहन्तम् सुवीर्याः उक्थे कवुस्विदन्तमः अयम् देवानुषेजने सोमः पूरुषु सूयते तस्ये हि प्रद्रवापिब अयम् ते स जयावति सुषोमाजापधि प्रियः आजीये मदिन्तमः मध्यराधसे महे चारुम् वदा जगृष्वरे ये हीन्द्रवापिब यदिन्द्रप्रागभागुधन्याग्वाहूयसे नृभिः आयाहियूयमासुभिः यद्वा प्रस्रवणे दिवो मादयासे स्वर्णरे यद्वा समुद्रे अन्धसः आत्वागेर्भिर्मामोनुभुवेयामि बभोजसे इन्द्रसोमस्य पीतये आद इन्द्रमहिमानम् भरयो देवते महाः तथेवहन्तु विभ्रतः इन्द्रगणेशपुस्तुषे महाम् उग्रजीशानकृत् ये हि नः सुतम् पिब सुतावन्तस्त्वा भयम् व्रजस्वन्तो हवामहे इदम् नो बर्हिरासदे यच्चिद्विषस्व तामसीन्द्रसाधारणस्त्वम् संवा भयम् भावामहे इदम् ते सौम्यम् मध्वदुःखम् अग्निभिर्नराः युषाण इन्द्रतत्तीव विश्वाङ्गर्यो विपश्चितो दिक्षस्तु यमागहि अस्मेधेहि श्रवो बृहत् जाता मे बृहतीनाम् दारा हिरण्यवीनाम् मादेवा भगवारिषत् सहस्रे बृहतीनामधिश्चन्द्रम् बृहत्पृथु शुक्रम् हिरण्यमाददे नपादो दुर्गहस्य मे सहस्रेण सुराधसः सरो देवेष्वक्रत हरोभिर्वोभिदत्वा सुमिन्द्रम् सबाधभूतये बृहद्गायम् तत्सुतसो मे अध्वरे भुवे भरणकारिणम् नयम् दुर्ध्यावरम् तेन स्थिरामुखोमदेषु क्षिप्रबन्धसः य आदित्या शतमानाय संभरे दाताय चित्रमुख्यम् यः सक्रो वृक्षो अस्योजो भागीयो हिरण्यजाः स ऊर्वस्य रेजयत्यपा पृथिवीन्द्रो गव्यस्य वृत्रः इषादम् चिद्यः पूरुषम् हृतम् वसूदित्वपदितासुरे वज्रीषु शिक्रो हर्यस्वैकरनदिरक्रत्वा यथावसत्
यद्भावन्तपुरक्षुदौरादिच्छूद्रगणाम् वयम् दत्त इन्द्रम्भरामसि यज्ञमुक्तम् दुरम्बराः स चासो मेषु पुरुहूतवज्रिगोपदा यद्युक्षसोमाः त्वमिद्धि ब्रह्मकृतेवाङ्गम् वसिष्ठस्त्वम् भरे भुवः अजमेन निगाह्योऽपि वेमेघवज्रिणम् तस्माभु अद्य समनास्त्वम् भरानूनम् भूषदश्रुते मृगश्चिदस्य वारणौ रामशिरामजुमेषु भूषति सेवन्नस्तोमम् जुषाणागहीन्द्रप्रचित्रया धिया कदून्वा अस्य ऋतमिन्द्रस्यास्ति पुंस्यम् तेनोऽनुगाम् श्रोमतेन नु शुश्रुवे ऋषः परिवृत्रः कदू महीरदृष्टा अस्य रवीषीः कदू वृत्रघ्नो अस्मृतम् इन्द्रो विश्वान् वेगनाढाङ्गहदृशमुदकृत्वापणीङ्ग्रभि अयङ्घादेवपूर्वेन्द्र ब्रह्माणि वृत्रहन् पुरोगमादः पुरुहूतवज्रिवो हृदिन्न प्रभरामसि पूर्वीश्चिद्धित्वेतु विपूर्मिन्नाससो भवन्त इन्द्रोदराः तिरश्चिदर्यः सपनावसो गहितविष्ठश्रुधिमेहवमम् वयम् घाते त्वे यद्वेन्द्रविप्रा अविष्मसि न हि त्वदन्यः पुरुहूतकश्चन मघवन्नस्ति मघिला तन्नो अस्यामदेरुरक्षुभो ओभिहस्तेरवस्मधि त्वन्नाभूति तव चित्रया धिया शिक्षा सविष्टगातुवित् सोमयित्वस्तुतो अस्तु कलयो मा बिभीतन अपेदेशद्भस्मायति स्वयम् घैषो अपायति